मनसो जातचक्षो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्चमुखान्तिरजायत नाभ्या आसीदन्तरिक्षगुं कृष्णोभ्यो सममतरामभ्यां भौमितिना श्रोत्रादधालोकान् भगवयन्नाथपुरुकेण हविगादेवाजन्यमदन्नतपसन्दोस्यासीदाज्यं ग्रीग्महिमः सरतवी सप्तास्यासन् परिदयश्री सप्तसमिताः कृताः देवाजतजन्तन्वाना अवजन् पुरुखं वसं माजनेन जन्मयजन्तदेवार्थानि धर्माणि प्रथमान्यासन्नादे अनागं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः नमस्ते रुद्रमन्यवहुतोदैकवे नमः बाहुल्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पाप्रकाशिनी दयानतन्वा सन्तमया गिरिसन्ताभिजागसी रामिवं गिरिसन्तास्ते विवर्गसवे शिवां गिरिरगां गुरुमाहिवं देहे पुरुखं जगता शिवेन मजसात्वा गिरिसाक्षा वदामसि जटानः सर्वमिच्छकरैष्मकुं सुमना अयवो जलविवता प्रथमो देव्यो विगतायं च सर्वाञ्जं भयं सर्वाच जातुरान्यो नाची परासुवा असौ जस्ताम्रो अरुण उतमुरुः सुमङ्गलः ये चैनगं रुद्रा अविलो दिक्षुत्रिताः साधसो वैवागुहेण धीमहे असौ यो पद्मदिनीलग्रीवो विलोहितः उदैनं गोपा अद्रसन्नुदः च नमोस्तु नीलग्रीवाय सहस्राक्षाय मीलुके हतो जे अस्य तद्वानो अन्तेभ्यो करन्नमः प्रमुञ्चनन्वनकमुपयोराज्ञो जम्मा जास्यते असैकवः पराता भगवो भमा वियन्दनो कपदिनो विशल्यो बाणवाहुताने सन्नशयानिकवः पुरुषनिकङ्गति जाते भगवते धनुः तयास्मान् बृहस्पतितमैक्षमया परिभुजा परिदे धन्वनो हेतिरस्मान् प्रणक्तु पुष्पतः अधो जयितुसराले अस्मन्नने हितं मा अवद्यहर्ष्वकं सहस्राक्षसने पुने निषिज्य शल्यानां मुखाशिवो नः सुमना भव नमस्तायुधाय मातताय विष्णवे उभाभ्यामुदते नमो बाहुव्यान्तव धन्वने मानो महान्तमुदमानो अर्थकं मानव चन्दमुदमानव चिदं मानोपदीः पितरं मोदमातरं मानः प्रियास्तन्वो रुद्रवीरिकः मानस्तोके गणये मान